अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। यत्पर्यन्तं 129 अभवत् वा 9 130 इदानीं करणीयम्। तर्हि विषयः अनुवर्तते, स एव विषयः आसीत् जगत्कारणम् इति। तत्र पूर्वं यदा विषयः अस्माभिः चर्चितः आसीत्, ह्यः एतस्मिन् विषये एका कारिका अस्माभिः आरब्धा। एकनिमेषः। तत्र कारिकायाः 128 सह 139 पर्यन्तं। रैट्। शब्दस्य व्यापकत्वम्, अर्थात् स्वप्नेऽपि वाग्रूपानुगमकत्वम् इत्यादिकम् उक्तम्। रैट्। इदानीम् अग्रे गच्छामः। तत्र अग्रिमः विषयः तदेव, तस्यैव अनुवृत्तिः। एकम् उदाहरणेन आचार्यः विषयं पुनः इतोपि अग्रे नयति। यथा इदानीं 130 ओके। एतदेव स्पष्टयति इति उक्तम्। अर्थात् एतस्य अवतारिका पूर्वतनविषयः एव, एतदेव तत्र क्रियते अग्रे चर्चा। श्लोकं वदामि, भवन्तः अपि अनुवदन्तु। अत्यन्तमतथा भूते अत्यन्तमतथा भूते निमित्ते श्रुत्युपाश्रयात् दृश्यते अलातचक्रादौ अलातचक्रादौ वस्त्वाकारनिरूपणा वस्त्वाकारनिरूपणा। पुनरेकवारम्। अत्यन्तमतथा भूते अत्यन्तमतथा भूते निमित्ते श्रुत्युपाश्रयात् दृश्यते अलातचक्रादौ अलातचक्रादौ वस्त्वाकारनिरूपणा। एवमस्ति। अत्यन्तम् अतथा भूते निमित्ते श्रुत्युपाश्रयात् दृश्यते अलातचक्रादौ वस्तु आकार निरूपणा इति अस्ति। अत्यन्तम् अतथा भूते निमित्ते श्रुत्युपाश्रयात् दृश्यते अलातचक्रादौ वस्तु आकार निरूपणा इति अस्ति पदच्छेदः। तत्र एवमस्ति निमित्ते। निमित्ते इत्युक्ते बाह्ये इत्यर्थः। निमित्ते कीदृशनिमित्ते? मूर्तनिमित्ते इति अस्माभिः तत्र अन्वेतव्यं भवति। यथा बाह्यवस्तु निमित्ते अत्यन्तम् अतथा भूतेपि, अर्थात्
असत्येपि इत्यर्थः। अतथा भूते इत्युक्ते पूर्णरूपेण नास्ति चेदपि तादृश कश्चन वस्तुविशेषः प्रपञ्चे नास्ति, संसारे नास्ति, तथापि तदेव अत्यन्तम् अतथा भूते इति। अत्यन्तम् अतथा भूते अर्थात् तद् नास्ति। यदा उदाहरणाय अलातचक्रं, शशविषाणं, खपुष्पम् इत्यादि रूपे अर्थे, इत्यादि रूपे अलातचक्रादौ इति अर्थात् अत्यन्तम् अतथा भूते अलातचक्रादौ। अलातचक्रं नाम किम् अस्ति? एतत् नास्ति। अलातचक्रमिति भवन्तः एक मशाल् इति वदति खलु, यदा तत्र अग्नि यत्र तदस्ति तद् एकं स्वीकरोति, एक काष्ठे अग्निदण्डः, तत्र अग्निः भवति तस्य अग्रे, मशाल् इति हिन्दी भाषायां वदति। तद् वेगेन भवन्तः वायुमध्ये तद् भ्रामयन्ति इति चिन्तयतु। यदि तद् भ्रामयन्ति तर्हि तत्र चक्रमिव दृश्यते। यदा वेगेन तद् भ्रामयति तर्हि किं भवति? तत् कथं दृश्येत? तत्र अग्नेः एकं चक्रमिव दृश्यते वेगेन भ्रामयति। तदेव अलातचक्रमिति उच्यते। अलातचक्रमिति मिथ्या अस्ति। अलातचक्रमिति तत्र तादृशं किञ्चित् चक्रं तु नास्ति एव। तत् केवलम् एवं भ्रामयति इति कृत्वा तत्र चक्रमिव दृश्यते। तर्हि तत् वस्तुतः सत्यं नास्ति, अत्यन्तम् अतथाभूतम् अस्ति। अर्थात् तत् पूर्णरूपेण तस्य असत्यता अस्ति, मिथ्या अस्ति, नास्ति एव। तथापि तद् दृश्यते चक्रमिव। एवं शशविषाणम् इति कोऽपि वदति, कश्चन शब्दः तत्र बोधः भवति। शशविषाणम् इति तु लोके नास्ति। शशः तस्य विषाणं शृङ्गः तु नास्ति एव। खपुष्पम् इति आकाशकुसुमम् इत्यपि नास्ति। परन्तु एतत् सर्वं नास्ति चेदपि एतत् सर्वम् अत्यन्तम् अतथाभूतम् अस्ति। तथापि किं भवति? श्रुत्युपाश्रयात्, शब्दनिमित्तेन, तत्र शब्दनिमित्तेन, शब्दकारणेन तत्र किं भवति? शब्देनैव अवबोधः भवति, न तु वस्तुतः। रूपेण वस्तु तस्य अवबोधः तु न भवति। अत्र सर्वत्र किमस्ति? श्रुत्युपाश्रयात्, शब्दनिमित्तेन, शब्दमाश्रित्य किं भवति? वस्त्वाकारनिरूपणा दृश्यते। वस्त्वाकारनिरूपणा इति मूर्तवस्तुनः स्वरूपमिव बुद्धेः विषयः भवति। वस्तुतः अलातचक्रं नास्ति, शशविषाणं नास्ति, खपुष्पं नास्ति, तथापि तदस्ति इत्येव भासते। तदेव वस्तु आकारनिरूपणा बुद्धिः। वस्त्वाकारनिरूपणा बुद्धौ दृश्यते इति। वस्त्वाकारनिरूपणा इत्युक्ते खपुष्पं भवत् सिद्धान्त इत्येवं शब्दप्रयोगः दृश्यते। अत्यन्त असन्तम् अपि अर्थं शब्द एव जनयति, सन्तमपि स एव जनयति। शब्दमूलिक इव सृष्टिः। अतएव शब्दसत्ताविहीनः कोऽपि अर्थः न लभ्यते। बाह्यसत्ताविहीनस्तु शशविषाणादिरूपो लभ्यते इति भावः। तत्र एवमस्ति, पश्यतु। यस्तु आकारनिरूपणा, तत्र सर्वम् एवमस्ति। अर्थात् किमस्ति तत्र? यानि वस्तूनि प्रपञ्चे नास्ति, तथापि न सन्ति, तथापि तदस्ति इत्येव भासते शब्दप्रयोगेण। यदा अलातचक्रमिव, यदा तदेव भवति। अलातचक्रं वस्तुतः नास्ति,
तदापि दृश्यते, तदापि दृश्यते, तत्र स्वरूपं नास्ति तदापि दृश्यते। एवमेवम् आकाशकुसुमं वा भवतु, यत् सर्वं भवति तत्र वस्तूनाम् अवबोधः केवलं शब्दद्वारा एव भवति। इत्युक्ते शब्दद्वारा वस्तूनाम् अवबोधः तु भवति इति तत्र भासते। यदा वयं मध्ये मध्ये कदाचित् वदामः, यदा एकस्य अपरं प्रति वदामः भवतः सिद्धान्तः खपुष्पमिव अस्ति, तर्हि अर्थबोधः जायते। भवतः मतं तु निराधारमस्ति, तत्र किमपि नास्ति इति तथा आशयः भवति तस्य। तर्हि एवमेव एतस्य आशयः एवमेव अस्ति। अत्यन्तं यदा मूर्तनिमित्ते अत्यन्तम् अतथाभूतेऽपि बाह्ये, अत्यन्तम् अतथाभूतेऽपि बाह्ये तादृशवस्तु नास्ति, तथापि अलातचक्रादौ अलातचक्रादिषु श्रुत्युपाश्रयात् शब्दनिमित्तेन वस्तु आकार निरूपणा दृश्यते। वस्तोः आकारः स्वरूपस्य ग्रहणं बुद्धेः विषयः भवति इत्यर्थः। तद् वस्तुतः अस्ति नास्ति इति विषयः नास्ति, भवति तथा तादृशबोधः भवति इत्याशयः। तत्र विशेषतया वक्तव्यं किमपि नास्ति। एतदेव अर्थात् प्रपञ्चस्य तत्र एषः विषयः शब्दद्वारा भवति इत्यर्थः। अर्थात् यत् अस्ति सत्यमेव अस्ति तदेव शब्देन भवति इति नास्ति। अतथाभूतविषयः अपि शब्देन अवबुद्धः भवति इत्यर्थः। इति श्रुत्याश्रयणेन भवति इत्यर्थः। अस्मिन् विषये तावदेव वक्तव्यमस्ति। अस्मिन् श्लोके ततोपि इतोपि किमपि अधिकं वक्तव्यं तु नास्ति। तर्हि पुनरेकवारम् अहं तस्य अन्वयं वदामि। निमित्ते अत्यन्तम् अतथाभूतेऽपि अलातचक्रादौ श्रुत्युपाश्रयात् वस्तु आकारनिरूपणा दृश्यते। बुद्धौ इति तत्र अध्याहर्तव्यं। वस्तु आकारनिरूपणा बुद्धौ दृश्यते इति अर्थः तत्र। इति तत्र अन्वयः करणीयः। तावदेव अस्ति तस्मिन् विषये वक्तव्यमस्ति। सरलः श्लोकः, सामान्यश्लोकः। अस्तु, पठामि। अत्यन्तमतथा भूते तथा भूते निमित्ते श्रुत्युपाश्रयात् निमित्ते श्रुत्युपाश्रयात् दृश्यते अलातचक्रादौ अलातचक्रादौ वस्त्वाकारनिरूपणा अन्तिमश्लोकः। अत्र वस्तुतः परमात्मनः जगत्कारणबोधक श्रुतीनाम् अविरोधाय शब्दस्यैव परमात्मरूपता महा। शब्द एव परमात्मा इति अत्र कथयितुम् आरभते। शब्द एव परमात्मनः जगत्कारणबोधक श्रुतीनाम् अविरोधाय। परमात्मा जगत्कारणमस्ति इति श्रुतयः कथयन्ति। परमात्मनः जगत्कारणता परमात्मनि वर्तते। इत्युक्ते एतत् जगत् कुतः? एतत् जगत् परमात्मनः संवृत्तः सम्भूतः इति अस्ति। परमात्मनः जगत्कारणता इति अस्ति। तादृशश्रुतयः सन्ति। परमात्मनि जगत्कारणत्वं तत्र उच्यते। तासां श्रुतीनाम् अविरोधाय शब्दस्यैव
अर्थात ताः श्रुतयः सन्ति परमात्मनः जगत्कारणत्वं वदन्ति, परमात्मा जगत्कारणम् अस्ति इति कथयन्ति। तादृश्यः श्रुतयः सन्ति। तासां श्रुतीनाम् अविरोधाय अर्थात् तस्यैव समर्थनं कृत्वा शब्दस्यैव परमात्मरूपताम् आह। अर्थात् शब्दः एव किमस्ति, शब्दः एव परमात्मा इति कथयितुम् अत्र आरभते। तदर्थम् एषः श्लोकः, एषा कारिका 131 पठामः। अभिप्रयोक्तुरात्मानं अप्रयोक्तुरात्मानं प्राहुर्शब्दमन्तरवस्थितम्। शब्दमन्तरवस्थितं प्राहुर् नास्ति रे, तद् मां दोषेण उक्तवान्। तत्र अभिप्रयोक्तुरात्मानं शब्दमन्तरवस्थितम्। प्राहुर्महान्तमृषभम् प्राहुर्महान्तमृषभम् येन सायुज्यमिष्यते। सायुज्यमिष्यते। एकवारम् अभिप्रयोक्तुरात्मानं शब्दमन्तरवस्थितम् प्राहुर्महान्तमृषभम् येन सायुज्यमिष्यते। अभि प्रयोक्तुः आत्मानं शब्दम् अन्तरवस्थितं प्राहुः महान्तं वृषभं येन सायुज्यम् इष्यते इति अस्ति पदच्छेदः। अपि प्रयोक्तुः आत्मानं शब्दम् अन्तरवस्थितं प्राहुः महान्तं वृषभं येन सायुज्यम् इष्यते इति अस्ति। एतत् किञ्चित् यदा महाभाष्यस्य पस्पशान्निके तत्र अस्ति खलु, चत्वारि पादानि इति तत्र श्लोकः अस्ति, मन्त्रः अस्ति, ऋग्वेदस्य मन्त्रः उद्धृतः। तमेव विषयं तत्र यद् उक्तं तदेव वृषभविषये वदति। क्षमः। प्रयोक्तुः इत्युक्ते किमस्ति? यः शब्दस्य उच्चारणं करोति सः, उच्चारयितुः इत्यर्थः। प्रयोक्तुः अन्तरवस्थितम् आत्मानं, शरीरस्य अन्तः अवस्थितम्, अन्तर्यामिणम् इत्यर्थः। अन्तर्यामी इत्यर्थः, तदेव अन्तरवस्थितम् इत्युच्यते। अन्तः शरीरान्तः, हृदयाकाशदेशे इत्यर्थः। अवस्थितम् इत्युक्ते प्रतिष्ठितम् इत्यर्थः। इत्युक्ते हृदयाकाशदेशे प्रतिष्ठितम् आत्मानं परमात्मतत्त्वम् इत्यर्थः। तर्हि यः शब्दस्य उच्चारणं करोति, उच्चारयितुः, अथवा स उच्चारयिता तु विवृतः अस्ति, वाग्रूपात् विवृतः अस्ति खलु। यदा वयम् अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन इति उक्तमस्ति। पूर्णसंसारः विवर्तः अस्ति, विवर्तवाग्रूपमस्ति। तर्हि विवृत्तवाग्रूपस्य जीवस्य इत्यर्थः प्रयोक्तुः इत्युक्ते। उच्चारयितुः, उच्चारयिता कः अस्ति? सोऽपि विवर्तः एव अस्ति। उच्चारयितापि विवर्तः अस्ति। कस्य विवर्तः? वाग्रूपस्य। वाग्रूपस्य विवर्तवाग्रूपस्य जीवस्य इत्यर्थः प्रयोक्तुः, सरलरूपेण उच्चारयितुः।
अंतरवस्थितम् आत्मानम् अंतः शरीरान्तः हृदयाकाशदेशे अवस्थितं प्रतिष्ठितं यदा तादृश प्रतिष्ठितं तत्र प्रयोक्तुः अंतरवस्थितम् आत्मानम् अंतर्यामिणम् आत्मानम् इत्यर्थः। आत्मानं शब्दं शब्दतत्त्वं महान्तं ऋषभम् अपि अर्थात् तं शब्दतत्त्वम् अधिकृत्य तस्य शब्दतत्त्वस्य विषये किं कथयन्ति? महान्तं ऋषभम् अपि श्रुतयः प्राहुः सर्वव्यापी ब्रह्मस्वरूपमिति श्रुतयः घोषन्ते। तं शब्दं तत्र उपलब्धियोग्यं शब्दं महान्तं व्यापकं सर्वव्यापी ऋषभं देवं स्वप्रकाशं ब्रह्मस्वरूपम् अपि प्राहुः इत्यपि प्राहुः। अर्थात् परमात्मा शब्दः तस्य अपरं महान्तं ऋषभम् इत्यपि नाम अस्ति इति प्राहुः। येन बुधैः सायुज्यमिष्यते। बुधैः बुधैः इत्युक्ते ये बुद्धिमन्तः ये तत्र अभ्यासं कुर्वन्ति तादृशं ते येन बुधैः अर्थात् येन वृषभेन येन शब्दब्रह्मणा किं भवति? बुधैः सायुज्यमिष्यते अर्थात् बुद्धिमन्तः विद्वांसः ते सायुज्यमिच्छते ते येन प्राप्नोति तद् व्याकरणेन प्राप्नोति इत्यर्थः। अर्थात् महान्तं ऋषभं शब्दस्वरूपं तेन सह ब्रह्मस्वरूपेण सह ये सायुज्यम् इच्छन्ति ऐक्यमिष्यते तेषाम् अयमेव मार्गः इति। शब्दमेव अविद्यावशं जीवम् अविद्यारहितं ब्रह्म च आहुः इति तत्त्वम्। शब्दमेव उद्दिश्य अविद्यावशात् जीवम् इत्युच्यते। अन्यथा पुनः जीवम् अविद्यारहितं ब्रह्म। यदि अविद्या भवति तत्र तर्हि जीवः, अविद्यारहितः भवति चेत् ब्रह्म। अविद्या एव तत्र भेदः। अर्थात् यदि अविद्या भवति तर्हि जीवः भवति अज्ञानम्, अविद्यारहितं भवति तत्र ब्रह्म भवति। अर्थात् तेन सह महान्तं ऋषभं ब्रह्मस्वरूपं तेन सह सर्वे सायुज्यम् इष्यन्ते, सर्वे सायुज्यम् इच्छन्ति। तदेव अन्तिमं कार्यम्। अर्थात् तेन सह सायुज्यम् एकीभवनं महता वृषभेण सह महान् वृषभः अविवेश इति। तत्र एवमस्ति, तत्र महाभाष्ये एवमुच्यते चत्वारि शृङ्गाः त्रयो अस्य पादाः द्वे शीर्षे सप्तहस्तासौ अस्य त्रिधा बद्धः ऋषभोरोरवीति महोदेवो मर्त्यान् आविवेश इति। एतद् भवन्तः पठितवन्तः व्याकरण अध्ययनस्य प्रयोजनानि इत्यत्र तत्र अस्ति। एतदेव पश्यतु, चत्वारि शृङ्गा त्रयो अस्य पादा सप्तहस्तासो अस्य त्रिधा बद्धा वृषभोरोरतीति महोदेवो मर्त्यान् आविवेश। तत्र किं वदति? तयः तं ऋषभम् इति कथयन्ति, ब्रह्मस्वरूपं ऋषभम् इति वदन्ति। किमर्थं ऋषभम् इति वदति? ऋषभम् इति एतेन कारणेन वदति, कामान् वर्षति इति ऋषभम् इति उच्यते। कामान् वर्षति इति ऋषभः, वर्षणात् इति तत्र उच्यते। तत्र चत्वारि शृङ्गाः इति तत्र वदन्ति। अद्वैतसंहितायाम् अस्ति।
तत्र महाभाष्ये पस्पशान्निकेऽपि एतस्य मन्त्रस्य उल्लेखः अस्ति। तत्र वदति तत्र एक ऋषभं तस्य चत्वारः शृङ्गाः इत्युक्ते चत्वारः शृङ्गाः इत्युक्ते परा पश्यन्ति मध्यमा वैखरी चत्वारि शृङ्गाः परा पश्यन्ति मध्यमा वैखरी इति एकः पक्षः। अपरः पक्षः तु नाम आख्यात उपसर्ग निपाताः इति। सुबन्ध तिङन्त आख्यात उपसर्ग निपाताः इति। पुनः त्रयो अस्य पादाः वर्तमान भावि भूत इति कालाः। तदनन्तरं पुनः किमुच्यते द्वौ शीर्षौ द्वे शीर्षे इत्युक्ते नित्यः शब्दः कार्यः शब्दः नित्यशब्दः तथा कार्यशब्दः इति उच्यते। नित्यः शब्दः कार्यः सप्तहस्तासौ सप्तहस्तासौ अस्य सप्तहस्ताः सप्तविभक्तयः त्रिधाबद्धः उदात्तम् अनुदात्त स्वरितम् इति त्रिषु स्थानेषु बद्धः इति उच्यते। तर्हि वर्षणात् वृषभ इति उच्यते। तर्हि तादृश त्रिधाबद्धः वृषः रोरवीति महोदेवो मर्त्यान् आविवेश इति। अर्थात् महोदेवः मर्त्यान् आविवेश महान् देवः शब्दः महान् देवः इत्युक्ते शब्दः मर्त्यान् मर्त्यमिति किमर्थमुक्तं मरणधर्माणः मर्त्यः इति प्रयोगः किमर्थं तेषु मरणधर्माणः मनुष्याः तान् आविवेश इति। अर्थात् मर्त्येषु कः अस्ति स एव अस्ति इत्यर्थः। कः महान् देवः ब्रह्मस्वरूपम् अस्ति। तर्हि तस्यैव विकारमस्ति एतत् सर्वम् इति कथनस्य आशयः। अर्थात् सर्वव्यापी ब्रह्मस्वरूपं महान्तं ऋषभम् इति प्राहुः येन बुधैः सायुज्यमिष्यते। बुधैः विद्वद्भिः तेनैव शब्दब्रह्मणा सह किमिच्छति तेनैव शब्दब्रह्मणा सह सायुज्यम् एकीभावम् इच्छति इत्यर्थः। तत्र सायुज्यम् इच्छति साक्षात्कारम् इच्छति इत्यर्थः। तदेव मोक्ष इत्युच्यते। यदि तेन शब्दब्रह्मणा सह अथवा तेन ऋषभेन सह साक्षात्कारः भवति इत्युक्ते साक्षात्कारः भवति चेत् तस्य मोक्षः इत्यर्थः इति तस्य आशयः। पुनरेकवारं तत्र पश्यामः। तत्र तस्य पुनरेकवारम् अन्वयं पश्यामः। प्रयोक्तुः अन्तरवस्थितम् आत्मानं शब्दं प्रयोक्ता यः जीवः तस्य अन्तः अवस्थितम् अन्तर्यामिणम् आत्मानं शब्दम् इति शब्दम् अन्तः यद् शब्दस्वरूपमस्ति तं श्रुतयः कथं प्राहुः कथम् उद्घोषयन्ति महान्तं ऋषभम् अपि महान्तं ऋषभम् इत्यपि श्रुतयः प्राहुः श्रुतयः कथयन्ति इत्यर्थः। अर्थात् अन्तर्यामिणं शब्दं सर्वेषामपि अन्तः वर्तमानं शब्दं किमुच्यते महान्तं ऋषभम् इत्यपि के प्राहुः श्रुतयः श्रुतिग्रन्थेषु तथा उच्यन्ते। अनन्तरं तेन ऋषभेण बुधैः सायुज्यमिष्यते। तेन ऋषभेण तेन शब्दब्रह्मणा किमिच्छन्ति सायुज्यं साक्षात्कारम् एकीभावम् इच्छति इत्यर्थः। इत्युक्ते तस्य आशयः परमात्मा एव शब्दः इति तस्य आशयः। परमात्मा ब्रह्मस्वरूप एव अस्ति शब्दः इति तस्य कथनस्य आशयः। स्पष्टमस्ति चेत् अग्रे गच्छामः।
पठामः एकवारम्। अपि प्रयोक्तुरात्मानम् अपि प्रयोक्तुरात्मानं शब्दमन्तरवस्थितम् शब्दमन्तरवस्थितं प्राहुर्महान्तमृषभम् प्राहुर्महान्तमृषभम् येन सायुज्यमिष्यते। येन सायुज्यमिष्यते। तावत्पर्यन्तं कश्चन विषयः तत्र समाप्तः। तदनन्तरम् इदानीम् अग्रे अनुवर्तते। अग्रिमः विषयः अस्ति तत्र श्लोकसङ्ख्या 132। एकः श्लोकः शब्दतत्त्वप्राप्ति इति विषयः तत्र 132 शब्दतत्त्वप्राप्ति। तदनन्तरं 33, 34, 35 चतुस्त्रिंशत्, 35 सर्वमपि वेदमूलकमस्ति इति प्रतिपादयति। धर्मः, व्यवहारः, आचारः, आगमः एते सर्वेपि वेदमूलकाः इति 33, 34, 35 कारिकाभिः प्रतिपाद्यते। तर्हि 32 कारिका 132 कारिका शब्दतत्त्वप्राप्ति, शब्दज्ञानेन ब्रह्म प्राप्ति, शब्दज्ञानं मोक्षहेतुः इति प्रतिपादयति। इति विषयः तत्र अग्रे तत्र विषयः। तस्मात् शब्दसंस्कारः एव शब्दब्रह्मसिद्धेः उपायः इति उच्यते। शब्दसंस्कारः एव शब्दब्रह्मसिद्धेः उपायः इति अत्र प्रतिपाद्यते। पठामः। तस्माद्यः शब्दसंस्कारः तस्माद्यः शब्दसंस्कारः तासिद्धिः परमात्मनः सासिद्धिः परमात्मनः तस्य प्रवृत्तितत्त्वज्ञः तस्माद्यः शब्दसंस्कारः तासिद्धिः परमात्मनः सासिद्धिः परमात्मनः तस्य प्रवृत्तितत्त्वज्ञः तस्य प्रवृत्तितत्त्वज्ञः तद्ब्रह्मामृतमश्नुते। ब्रह्मामृतमश्नुते। पश्यतु। तस्मात् यः शब्दसंस्कारः सा सिद्धिः परमात्मनः तस्य प्रवृत्तितत्त्वज्ञः तद् ब्रह्मामृतम् अश्नुते इति उक्तं। तत्र एवमस्ति। अर्थात् किम् उच्यते तत्र विषयः एवमस्ति। तस्मात् यः शब्दसंस्कारः सा सिद्धिः परमात्मनः तस्य प्रवृत्तितत्त्वज्ञः तद् ब्रह्मामृतम् अश्नुते इति पदच्छेदः। ब्रह्मामृतम् अश्नुते। तस्मात् इत्युक्ते यदा इदानीं पूर्वोक्त महात्म्यं शब्दस्य अस्ति इति कारणेन। तस्मात् इत्युक्ते एतावत् पर्यन्तं शब्दस्य महत्त्वं प्रतिपादितं तेन कारणेन तस्मात् इत्यर्थः। अर्थात् पूर्वोक्त सर्वविधमाहात्म्यं शब्दस्य अस्ति इति हेतोः इत्यर्थः। पूर्वोक्त सर्वमपि माहात्म्यं शब्दस्य अस्ति इति कारणेन यः शब्दसंस्कारः
शब्दसंस्कारः नाम किमस्ति? असाधुशब्देभ्यः साधुशब्दान् विविच्य यदवगमनं प्रयोगः एतत् सर्वं शब्दसंस्कारस्य भागः। साधुशब्दानां प्रयोगः, असाधुशब्दानां अप्रयोगः, एतत् सर्वं शब्दसंस्कारस्य भागः। शब्दसंस्कारः इत्युक्ते असाधुशब्दान् निष्कास्य असाधुशब्दान् त्यक्त्वा साधुशब्दानां प्रयोगः शब्दसंस्कारः। शब्दसंस्कारः सः अस्ति। तर्हि तस्मात् यः शब्दसंस्कारः अर्थात् परमात्म पूर्वोक्त माहात्म्यं शब्दस्य अस्ति इति कृत्वा यः शब्दसंस्कारः सा परमात्मनः सिद्धिः अस्ति इति। सा बुद्धि कीदृशी बुद्धि? सा ज्ञानजन्य बुद्धि। सा ज्ञानजन्य बुद्धि परमात्मनः प्राप्तिमार्गः अस्ति इत्यर्थः। सिद्धिः अस्ति अस्ति इति अस्माभिः तत्र योजनीयम्। अस्ति इति तत्र नास्ति, प्राप्तिमार्गः अस्ति इत्यर्थः। तस्मात् यः शब्दसंस्कारः सा परमात्मनः सिद्धिः अस्ति। स्पष्टमस्ति। वो शब्दसंस्कारः किं भवति? प्राप्तिमार्गः अस्ति। कस्य प्राप्तिमार्गः अस्ति? परमात्मनः प्राप्तिमार्गः अस्ति। तर्हि कथं? सा बुद्धि कीदृशी बुद्धि? ज्ञानजन्या बुद्धि परमात्मनः सिद्धिः अस्ति। सिद्धिः नाम प्राप्तिः इत्यर्थः, प्राप्तिमार्गः इत्यर्थः। तस्य इत्युक्ते साधुशब्दस्य इत्यर्थः। तस्य इत्युक्ते साधुशब्दस्य प्रवृत्तितत्त्वज्ञः। प्रवृत्तितत्त्वज्ञः इत्युक्ते किमस्ति? प्रवृत्ति, तस्य प्रवृत्ति, शब्दस्य प्रवृत्ति। यथा वयं तत्र उक्तवन्तः षड्भावविकाररूपाः प्रवृत्ति। शब्दस्य प्रवृत्ति कथं भवति? साधुशब्दस्य प्रायोगिकबुद्धिः यस्य अस्ति, प्रायोगिकं ज्ञानं यस्य अस्ति, सः तत् ब्रह्मामृतम् अश्नुते। तद् ब्रह्मामृतम् अश्नुते, ब्रह्ममयम् अमृतम् अश्नुते। अर्थात ब्रह्मणा सह एकीभवति इत्यर्थः। औपनिषदम् अमृतम् इति। ब्रह्मामृतं नाम किमस्ति? ब्रह्मसायुज्यम् इत्यर्थः। ब्रह्मामृतं नाम ब्रह्मसायुज्यम् इत्यर्थः। तद् ब्रह्मसायुज्यं प्राप्नोति इत्यर्थः। अर्थात पुनः आशयम् एकवारं पश्यामः। शब्दसंस्कारः नाम शब्दस्य संस्कारः असाधुशब्देभ्यः साधुशब्दान् विविच्य ज्ञानं, तस्य प्रयोगज्ञानम्। एतत् सर्वं व्याकरणशास्त्र शब्दस्य यः अर्थः सम्यक् अस्ति तत् ज्ञात्वा तस्य प्रयोगः, एतदेव वस्तुतः शब्द ब्रह्म साक्षात्कारस्य मार्गः। एकः शब्दः सुप्रयुक्तः अथवा सुष्ठु प्रयुक्तः स्वर्गे लोके च कामधुक् भवति इति महाभाष्ये अस्माभिः पठितं पस्पशाल्ये। किं वदति? एकः शब्दः सम्यक् ज्ञातः, सुष्ठु प्रयुक्तः, सः स्वर्गे
लोकाधुक् भवति इति वदति। कामधेनु इव सर्वान् कामपूति सः शब्दात् सा वाक् इति तादृशी शक्ति वचसः अस्ति, शब्दस्य अस्ति इति महाभाष्यकारः श्रुतिषु अपि प्रतिपादयति। ज्ञानमेव शब्दसाधुत्वज्ञानमेव ब्रह्म प्राप्ति उपायः इति एतस्याः सामान्यतः आशयः। तावदेव एतस्मिन् विषये वक्तव्यम्, अधिकं किमपि तत्र वक्तव्यं न दृश्यते। तस्मात् शब्दसंस्कारः अन्य सर्वं यदा तत्र एतत् सर्वं विवरणमस्ति तद् भिन्नभिन्नमतेषु भिन्नभिन्नदर्शनग्रन्थेषु एतस्मिन् विषये किं प्रतिपादयति इति किञ्चित् दीर्घं विवरणमस्ति अत्र, परन्तु सन्दर्भानुसारम् एतस्य इदानीम् आवश्यकता नास्ति इति कृत्वा अहम् एतत् न विवरामि। भवन्तः यदा समयानुसारं द्रष्टुं शक्नुवन्ति, कारणं बहु दीर्घं विवरणं तत्र दत्तमस्ति, आवश्यकता नास्ति। अन्वयः तस्मात् यः शब्दसंस्कारः सा परमात्मनः सिद्धिः अस्ति, तस्य साधुशब्दस्य प्रवृत्तितत्त्वज्ञः प्रायोगिकज्ञाता तत् ब्रह्मामृतम् औपनिषदम् अमृतं ब्रह्मं किं भवति अश्नुते आस्वादयति। अश्नुते इति शब्दब्रह्मणा परब्रह्मणा सह यस्य शब्दज्ञानमस्ति शब्दसंस्कारः अस्ति सः परब्रह्मणा सह एकीभवति इति तस्य आशयः। इत्युक्ते तस्य मोक्षः भवति, ब्रह्मप्राप्त्युपायः अस्ति साधुशब्दज्ञानम् इति एतस्य कथनस्य आशयः। ब्रह्मप्राप्तिनिमित्तं साधुशब्दज्ञानम् आवश्यकम्, साधुशब्दज्ञानेन ब्रह्मप्राप्तिः भवति इत्यर्थः। इति एतावत्पर्यन्तम् अहम् उक्तवान्। तद् केवलम् एकः श्लोकः ब्रह्मप्राप्त्युपायविषये प्रतिपादितः। तदनन्तरम् अहम् उक्तवान् कारिकात्रयं सर्वमपि वेदमूलकम् इति प्रतिपादयति। अर्थात् धर्मः, व्यवहारः, आचारः, आगमः एतत् सर्वं वेदमूलकमस्ति इति त्रिषु कारिकासु आचार्यः प्रतिपादयितुम् इच्छति। तस्मात् वयं तत्र प्रथमम् एकां कारिकाम् इतोपि पश्यामः। एतां कारिकां पठामः, तदनन्तरम् अग्रिमां कारिकां पठामः। तस्माद्यः शब्दसंस्कारः तस्माद्यः शब्दसंस्कारः सा सिद्धिः परमात्मनः सा सिद्धिः परमात्मनः तस्य प्रवृत्तितत्त्वज्ञः तस्य प्रवृत्तितत्त्वज्ञः तद्ब्रह्मामृतमश्नुते। अग्रिमा कारिका न चात्वकर्तृकं कश्चित् आगमं प्रतिपद्यते बीजं सर्वागमापाये त्रय्येवातो व्यवस्थिता। पुनरेकवारं न चात्वकर्तृकं कश्चित् आगमं प्रतिपद्यते बीजं सर्वागमापाये त्रय्येवातो व्यवस्थिता। व्यवस्थिता इति
अत्र विषयः एवमस्ति। वयं पूर्वश्लोके पठितवन्तः शब्दसाधुत्वज्ञानेन यः संस्कारः भवति सः संस्कारः ब्रह्मप्राप्तेः उपायः भवति इति उपायः अस्ति। तादृशः संस्कारः व्याकरणाध्ययनेन प्राप्नोति इत्यपि उक्तम्। व्याकरणाध्ययनेन प्राप्नोति इति उक्तम्। परन्तु एतद् व्याकरणशास्त्रम् अथवा व्याकरणदर्शनं पौरुषेयमस्ति। पौरुषेयमस्ति इति कृत्वा प्रमादस्य कृतेपि अवसराः सन्ति, दोषाणां कृतेपि अवसराः सन्ति। तस्मात् पूर्वोक्त शब्दसाधुत्वज्ञानेन मोक्षः भवति इति तु तत् सत्यमस्ति वा इति संशयः। कारणम् अपौरुषेयः नास्ति व्याकरणदर्शनं। तेन कारणेन पुरुषसहितदोषाः अपि तत्र भवितुम् अर्हन्ति। तर्हि कथं तद् मोक्षसाधनं भवति इति प्रश्नः। तस्य उत्तरमस्ति एषा कारिका। कश्चित् पुरुषः इति अध्याहर्तव्यम्। कश्चित् पुरुषः यः आगमानुसारी पुरुषः यः भवति, कश्चित् पुरुषः आगमं स्वस्य प्रामाणिकं ग्रन्थं, कश्चित् पुरुषः आगमं स्वस्य प्रामाणिकं ग्रन्थं, कश्चित् कदापि कदाचिदपि कश्चित् सांख्यादिः आगमं किमस्ति अकर्तृकम् आगमं जातु अकर्तृकम् इति न प्रतिपद्यते। अरे कं दर्शनम् अकर्तृकम् इति वक्तुं शक्यते? कोऽपि वा भवतु आगमानुसारी यः चिन्तयति सः कदापि एतद् वक्तुं न शक्नोति तस्य आगमं किं नास्ति इति, किमस्ति इति, अकर्तृकमस्ति इति। अरे सांख्यादीनां सांख्यकपिलादि कपिलः सांख्यदर्शन, तर्हि कपिलः सांख्यदर्शनस्य कर्ता एव अस्ति। कथं वक्तुं शक्यते? सांख्य यः सांख्यः अस्माकं शास्त्रं तत्र किमस्ति अपौरुषेयमस्ति इति कथं वक्तुं शक्यते? यः वेदान्ती कथं वक्तुं शक्नोति ब्रह्मसूत्रम् अकर्तृकमस्ति इति? न शक्यते, तस्य सर्वं कर्ता अस्ति एव। तर्हि कोऽपि वा एतत् वक्तुं न शक्नोति। किं कश्चित् पुरुषः आगमः जातु, जातु इत्युक्ते कदापि कदाचिदपि इत्यर्थः। जातु इत्यस्य कदाचिदपि इत्यर्थः। जातु अकर्तृकम् इति न प्रतिपद्यते, न स्वीकरोति इत्यर्थः। कपिलादिदर्शनम् अकर्तृकम् अपौरुषेयं न प्रतिपद्यते, न स्वीकरोति। किमर्थम् इत्युक्ते सर्वागमेषु कर्तृपरिग्रहस्य दृढस्मरणात् एकैकं दर्शनम् एकैकस्य कर्तुः नाम्ना एव प्रसिद्धमस्ति। गौतमः तस्य न्यायसूत्राणि, कणादः तस्य वैशेषिकं, जैमिनी मीमांसा, एतत् सर्वं पौरुषेयमस्ति, सर्वमस्ति, पौरुषेयमस्ति। परन्तु किमस्ति? एते सर्वे एतानि दर्शनानि सर्व आगमाः, तेषां सर्वेषामपि आगमानाम् अपाये नाशेऽपि। तदेव सर्वागमापाये। सर्वागमापाये इत्युक्ते कः अर्थः? सर्वागमापाये इत्युक्ते यथा सर्वेषाम् आगमानां विनाशे कालेपि अतः आदौ बीजं त्रयी एव व्यवस्थिता इति। अर्थात् यदा सर्वं नश्यति चेदपि किं तिष्ठति? तद् युगारम्भे तद्भवति। किम्? अतः
अर्थात् आगमः वस्तुतः अपौरुषेयमस्ति। किमर्थं? त्रयी विद्या अस्ति खलु, त्रयी एव व्यवस्थिता आसीत्। माने सर्व आगमाः अपि यदा युगारम्भे सर्वागमापायेपि आदौ बीजम् अर्थात् सर्वेषामपि आगमानां बीजम् अपौरुषेयं यत्रयी ऋग्यजु साम वेदत्रयी एव व्यवस्थिता आसीत्। तदेव सुरक्षितमासीत् पूर्वम्। अन्य सर्वम् आगच्छति गच्छति, अन्ये आगमाः व्याकरण अन्यदर्शनानि आगच्छति गच्छति, परन्तु त्रयी विद्या ऋग्यजु साम इति त्रयी विद्या किमस्ति? सुरक्षितरूपेण तिष्ठति, व्यवस्थिता आसीत् इत्यर्थः। एवमस्ति। प्रलयः इति भवति, महाप्रलयः। महाप्रलये सर्वं नश्यति, परन्तु तत्र ओंकारस्वरूपम् ओंकारस्वरूपा प्रणवस्वरूपा त्रयी विद्या तदनाद्यन्तमस्ति। तेन कारणेन तत् पुनरपि तिष्ठेत्, तस्य नाशः न भवति। तस्मिन् काले प्रलयकाले कपिलादीनाम् आगमादयः न भवन्ति, तत्सर्वं नश्यति। पुनः पुनरपि भवति, अर्थात् यदा ते तद् नश्यन्ति सर्व आगमाः, तदनन्तरं प्रलयोत्तरकाले पुनः आगमाः भवन्ति। तर्हि कुतः भवन्ति? एतस्मात् एतस्याः त्रयी विद्यायाः भवति। तेन कारणेन ते अपि आगमोन्मूलकाः। पुनरपि वेदत्रयीम् आश्रित्य आगमाः भवन्ति। तर्हि तेन कारणेन प्रलयानन्तरं तर्हि ते अपि आगममूलकाः भवन्ति। तस्मात् एतस्य प्रपञ्चस्य सर्वाणि दर्शनानि नास्तिक आस्तिक भेदेन विना, नास्तिको वा दर्शनं भवतु आस्तिको वा दर्शनं भवतु, तत्सर्वं प्रणवमूलकमस्ति, ओंकारस्वरूपमस्ति, ओंकारमूलकमस्ति इति अस्मद्मतम्। तस्मादेव आचार्यैः सम्बन्धितदर्शनानाम् अपौरुषेयत्व व्यवहारः। वस्तुतः पौरुषेयं, परन्तु आगममूलकमस्ति इति कृत्वा अपौरुषेयत्व व्यवहारः। प्रणवमूलकमस्ति व्याकरणं, प्रणवमूलकमस्ति व्याकरणं, तस्मात् व्याकरणमपि आगमः अस्ति। प्रणवमूलकः अस्ति मूलकमस्ति व्याकरणं, तेन प्रणवमूलकत्वेन व्याकरणमपि आगमः अस्ति। तेन कारणेन व्याकरणागमेन व्याकरणागमद्वारा मोक्षः भवितुमर्हति, साक्षात्कारः भवितुमर्हति इति वाक्यपदीयकारस्य मतम्। तस्मात् एतदपि मोक्षसाधनमस्ति, व्याकरणागममपि आगममूलकमस्ति इत्यर्थः। तेन कारणेन एतदपि मोक्षसाधनं भवति इति तस्य आशयः। कश्चित् पुरुषः आगमं जातु अकर्तृकम् इति न प्रतिपद्यते, तत् कोऽपि न अङ्गीकरोति अकर्तृकम् इति। परन्तु सर्वागमकाले सर्वप्रलयकाले सर्वं नश्यति, पुनरपि तद् यदा आयाति तत्तु आगममूलक एव, आगमत्रयी विद्याः एव भवति। सर्वागमापाये कालेपि अतः आदौ बीजं त्रयी एव व्यवस्थिता आसीत् इत्यर्थः। अर्थात् आदौ इत्युक्ते युगारम्भे बीजम् आगमबीजं किमासीत्? त्रयी एव। प्रलयानन्तरकालेपि आगमः जायते, तर्हि तस्य बीजं कुत्र? तस्य बीजमस्ति त्रयी, अर्थात् ऋग्यजु साम एव व्यवस्थिता। तत्रैव वस्तुतः एतेषां सर्वेषां सुरक्षितं स्थानम् आसीत् इति तस्य आशयः। सर्वागमापायेपि आदौ युगारम्भे बीजम् आगमबीजं
त्रयी एव व्यवस्थिता आसीत्। न चात्वकर्तृकं कश्चित् न जात्वकर्तृकं कश्चित् आगमं प्रतिपद्यते आगमं प्रतिपद्यते बीजं सर्वागमापाये बीजं सर्वागमापाये त्रय्येवातो व्यवस्थिता। त्रय्येवातो व्यवस्थिता। अस्तु, अत्र तिष्ठामः वयम्।